ॐ श्री गणेशाय नमः। अथ श्री सूर्यवरदस्तोत्र विनियोगः। ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ॐ कीलकम्। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यान सुरगणपितृयक्षसेवितं यसुरनिशाचर सिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा। समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोष्णुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिचोषिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान्। सुरपितृगणयक्षसेवितं यसुरनिशाचर सिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः। विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान्। ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः
श्रीसूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्रीसूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानं सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा। संवत्सरकरो स्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोषुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिचोषिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान्। सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः। विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान्। ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः।
अथ ध्यानम् सुरगणपितृयक्षसेवितम् यसुरनिशाचरसिद्धवन्दितम् वरकनकहुताशनप्रभम् प्रणिपतितोऽस्मि हिताय भास्करम् सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकदवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता राम बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः
गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्योर्यमा भगस्त्वष्टा उषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायण। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरो स्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोष्णुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिचोषिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान्। सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान्। लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम्। इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः। विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान्। ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानं सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः। गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं।
धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्योर्यमा भगस्त्वष्टा उषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकदवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान्। ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानं सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। ॐ सूर्योर्यमा भगस्त्वष्टा उषार्कः सविता रविः गभस्तिमानजः कालो
मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायण सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा समवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोष्णुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यान सुरगणपितृयक्षसेवितं यसुरनिशाचर सिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायण सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर
ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपां देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकदवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यान सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायण सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च
कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोष्णुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता राम बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यानं सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो
विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्ष्यः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकदवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यान सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायण सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः
कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता राम बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यानं सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायण सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहनिः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः
स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकदवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान् ॐ अस्य श्री सूर्याष्टोत्तरशतनाम स्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ॐ कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यान सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्दनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्यामासा ऋतुस्तथा समवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽशुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचोषिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुसान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः
नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युधिष्ठिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्कर सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्जयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनाः समाहितः विमुञ्चते शोकद्रवाग्निसागरान् लभेत कामान् मनसा यथेप्सितान्